से वा <laughs> <तेशिये. laughs> ॐ प्रवरो श्रीशिवसहस्रनामस्तो स्थिरस्तानुप्रभुर्भेमप्रवरो वरदोवरः सर्वात्मस्सर्वविख्यातः सर्वः सर्वकरो कण्डे च सर्वाङ्गः सर्वभावनः हरच्च हरणाक्षच्च सर्वभूतहरप्रभुः प्रवृत्च नि शाश्वत ध्रुव शमशान वी भगवान्को गोचरोधन अभिवाद्यो महाकर्म तपस्वीत उन्मत्वेश प्रचन्नसलोक प्रजापति महारूपो महाकाजो वृशूप महायशः महात्मा सर्वभूतात्मा विश्वरूपो महाहनुः तर्शितात्मा प्रसादो नीलोहितः पवित्रञ्च महाञ्चैव नियमो नियमाश्रितः सर्वकर्मा स्वयंभूता आदिरादिकरो निधिः सहस्राक्षो विशालाक्षसोमो नक्षत्रसाधकः चन्द्रसूर्य निः ग्रहो ग्रहपतिर्वरः आदिरन्तोलयः कर्ता मृगपाणार्बणोनगः महातपाघोरतपः आधीनो धीनसाधकः संवत्सरकरोमन्त्रप्रमाणं परमं तपः योगियोज्यो महाबीजो महारेता महाबलः सुवर्णरेता सर्वज्ञाः सुबीजो बीजवाहनः दशबाहुस्वनिमिषो नीलकण्ठ उमापतिः विश्वरूपस्वयं श्रेष्ठो बलवीरो बलोगणः गणकर्ता गणपतिर्विग्वासः काम एव च मन्त्रवित्परमो मन्त्रः सर्वभावकरोहरः कमण्डलुधलो द्वे भानहस्तकपादवान् अशनीशतघ्नीकड्ढीपट्टसे चायुधीमहान् स्रुवहस्तस्वरूपच्च तेजस्तेजस्करोनिधिः उष्णीचुभक्तच्च उदग्रो विनतस्तधा दीर्घच्च हरिकेशच्च सुतीर्ढः कृष्ण एव च शृगालरूपसिद्धार्थो मुण्डः सर्वशुभङ्करः अजश्च बहुरूपच्च गन्धधारी कपट्यपी ऊर्ध्वरेता ऊर्ध्वलिङ्गा बूर्धशायी नभत्सलः त्रिजटिशीरवासा च रुद्रसेनापतिर्विभुः अहं चरो नक्तञ्चरतिक्मन्यु सुभर्क्षसः गजः दैत्यः कालो लोकधाता गुणाकरः सिंहशार्धूलरूपच्च आर्दचर्माम्बरावृतः कालयोगी महानाद सर्वकामचतुष्पदः निशाचरप्रेतचारी भूतचारी महेश्वरः बहुभूतो बहुधर गतिः नृत्यप्रियो नित्यनर्तो नर्तकः सर्वदा महाघोरतपाशूरो नित्यो निहो निरालयः सहस्रहस्तो विजयो व्यवसायो शतन्द्रितः अदर्षणो धर्षणात्मा यज्ञः कामनाशकः दक्षजागापहारी च सुसहो मध्यमस्तदा तेजोपहारी बलः मुदितोर्धो जितो वरः गम्भीरघोषो गम्भीरो गम्भीरबलवाहनः न ग्रोदरूपो न क्रोदो महाकायो महासनः विक्ष्वक्सेनो हरिर्यज्ञा संयुगपीडवाहनः तीक्षतापच्च हर्यश्व सहायः कर्मकालवेत् विष्णुप्रसादितो यज्ञ समुद्रो बडवामुकः हुताशनसहायच्च प्रशान्तात्मा हुताशनः उग्रतेजा महातेजा जज्ञो विजयकालवेद् ज्योतिषामयनं सिद्धि सर्वविग्रह एव च शिकिमुण्डी वैष्णवी मूर्तिजोमूर्तगोबली वैष्णवीपनवेताली कालकटङ्कटः नक्षत्रविग्रहमति गुणबुद्धिर्लयो प्रजापतिर्विश्वबाहु प्रजापतिर्विश्वबाहुविभागः सर्वतोमुखः विमोचनस्व शरणो हिरण्यकवचोद्भवः मेड्रजो बलचारी च चा, महीचारीस्तुतस्तदः सर्वतुर्यनिनादी च सर्ववाद्यपरिग्रह व्यालरूपो गुहवादी ग्रहमालीतरङ्गवेत् त्रिदशत्रिकालदृक्कर्मा सर्वबन्धविमोचनः बन्धनस्व सुरेन्द्राणां ज्युतिषत्रिविनाशनः सांख्य प्रसादो दुर्वासावसाधुनीषे प्रस्कंदनों विभाग सर्वचारी दुर्वासा वासवो दुर्वासवासहोमर हेमो हेम कलो यधारीधरोतम लोहिताक्षो महाक्ष विजयाक्षो विशारद सङ्ग्रहो निग्रहकर्ता सर्पचीरनिवासनः मुक्षो मुक्षच्च देहच्च काहलिः सर्वकामदः सर्वकालप्रसादच्च सुबलो बलरूपभृत् सर्वकामवरश्चैव सर्वदः सर्वतोमुखः आकाशनिर्विरूपच्च निपाते ह्यवशःखः रोद्ररूपं शुरादित्यो बहुरश्मिसुवक्षसी वसुवेगो महावेगो मनोवेगो निशाचर सर्ववासी ऋयावासी उपदेश करो रहा कर मुनि रात्मा निरादों का संभग्यक्य सहस्रदा है पक्तिशा पल्खरु पच्छा आदिदीप्तो विशांपते ही उनमादो वामदेवच्च वामच्च प्राग्दक्षण उदज्ञुकः सिद्धयोगी महाहर्षा सिद्धार्थ सिद्धसाधकः भिक्षुच्च भिक्षुरूपच्च विपणो मृदुरव्ययः महासेनो विका विशाखच्च षष्ठिभागो गवांपतिः वज्रजिह्वच्च निष्किम्भे च मोस्तम्भव एव वृत्तावृत्तकरस्तालो मधुर्मधुकलोचनः वाचस्पचो वाचसनो नित्यमाश्रितपूजितः ब्रह्मचारी लोकचारी सर्वचारी विचारवेत् ईशान ईश्वरः कालो निशाचारी पिनाकभृत् निमित्तस्तो निमित्तञ्च नन्दिर्नन्दिकरो हरिः नन्दीश्वरच्च नन्दी नन्दनो नन्दिवर्धनः बगहारी निहान्तच्च कादो ब्रह्मपितामहः चतुर्मुखो महालिङ्गश्चारुलिङ्गस्तथैव च लिङ्गाध्यक्षसुराध्यक्षो योगाध्यक्षो युगावः युगा बीजाध्यक्षो बीजकर्ता आद्यात्मानुगतो बलः इतिहासङ्कल्पच्च गौतमोदनिशाकरः धम्भो ह्यम्भो वै वश्यो वशिकरः कलिः लोककर्ता पशुपतिर्महाकर्त्यहनौषधः अक्षरं परमं ब्रह्मा बलवान् शक्त एव च नेतुर्षणीतिशुद्धात्मा शुद्धो मान्यो गतागतः बहुप्रसादसुस्वप्नो दर्पणो दत्त्वमित्रजेत् वेदकारो मन्त्रकारो विद्वान्समरवर्धनः महामेघनिवासी च महाघोरो वशीकरः अग्निज्वालो महाज्वालो अतिधूम्रो हविः वृषणः शङ्करो नित्यं वर्चस्वी धूमकेतनः नीलस्ताङ्गलुभ्यच्च शोभनो निरवग्रः स्वस्ता दस्वस्त भावच्च भागी भाग करो लघुहो उत्संगच्च महांगच्च महागर्भ परायणः उष्ण कृष्णवर्ण स्वर्णच्च इन्द्रियं सर्वदेहिनां महापादो महाहस्तो महाकायो महायशः महामुढः महामात्रो महानेत्रो निशालयः महान्तको महाकर्णो महौष्टच्च महाहनु महानाशो महाकुम्भुर्महाग्रीवश्मशानभाक् महावक्षा महोरस्को ह्यन्तरात्मा मृगालयः लम्बनो लम्बितोच्चष्ठ महामायपजोलिधिः महादन्तो महाद्रंष्टो महाजुह्वो महामुखः महानको महारो महा महाकेश महाजट प्रसन्नच्च प्रसादच्च प्रत्ययो गिशादन स्नेहोस्ने वा अजित महामुन वृक्षा वृक्षकेचो रनो वायुवाहन गंडलीमेधा चेवाधिपतिव अदर्शन साम स्वा श्रामितेक्षणः यजुपादकुजो गुह्या प्रकाशो जङ्गमः सधा अमोघार्धप्रसादच्च अभिगम्य सुभुदर्शनः उपकारप्रियः सर्वकनकः काचनच्छिभिः नाभिर्नन्दिकरो भाव पुष्करस्तपति स्थिरः यज्ञो यज्ञसमाहितः नक्तङ्करच्च कालच्च मकरः कालपूजितः सगदोगनकालच्च भूतवाहनसारधिः भस्माशयो भस्मगोप्ता भस्मभूतस्तरुर्गुणः लोकपालस्तधा लोको महात्मा सर्वपूजितः शुक्लस्त्रिशुक्लसम्पन्नाशुचिद्भूतनिषेमितः आश्रमस्तक्रियावस्थो विश्वकर्मा मतिर्वरः विशालशाखसाम्भ्रोष्टो शम्भुजाल सुनिच्छलः कपिलकपिलशुक्ल आजुच्छैव परोपरः गन्धर्वोशतिस्तारक्षसुवे विज्ञेयसुशारदः परश्वधायुधो देव्यो शनुकारे सुभान्धवः तुम्बवीनो महाक्रोधा जनेशयः उग्रो वंशकरूपवंशो वंशनादोह्यनिन्दितः सर्वाङ्गरूपो मायापि सुहृजोह्यनिलो नलः बन्धनो बन्धकर्ता च सुबन्धनविमोचनः स यज्ञारी स कामारी महाद्रंष्टो महायुतः बहुधा निन्दितः अमरेशो महादेवो विश्वदेवो अहिर्विद्यो नीलापच्चाचेकिता नो हरिस्तदः अजैकपाचकापाले त्रिशङ्कुरजितः शिवः धन्वन्तरिर्धोमकेतोस्कन्दो धाता शक्रच्च्च्च्च्च विष्णुच्च मृस्पृष्च ध्रुवोधर प्रभावर्वगोवायो अर्य सीताच्च विधाता चंधाता भूतभ विधुर्वर्न विभवी चर्वकाम पद्मनाभो महागर्भा चंद्रवक्तो निदोद बलवांचोपाच पुराण पुण्यचुरी कुकर्ता कुल वासी कुभू गुनौष सर्वाशयोग गर्भचारी सर्वेश प्राणीना पति देवदेव सुखा सता सदातरत्जे कैलासगिरीवासी चिमविशंश हा। कूलहारी कूलकर्ता बहुविद्यो बहुप्रद र्धके वृक्षो वकुलश्चन्दनस्पदः सारग्रीवो महाशत्रो हलोलच्च महौषधः सिद्धार्थकारिसिद्धार्थछन्दो व्याकरणोत्तरः सिंहनादस्सिंहद्रंष्टा सिंहगः सिंहवाहनः प्रभावात्मा जगत्कारः कालो लोकहितस्थलु सारङ्गो नवचक्राङ्गाकेतुमालीसभावनः भूतादयो भूतपती अहोरात्रिमनिन्दितः बाधितः सर्वभूतानां निरयच्च विभुर्भवः अमोघ स्वयं तो भोजनप्राणधारणः धृतिमान्मतिमान् संस्कृतच्च युगादिपः गोपालीपतिर्गोम गोचर्म वसनोहरी हिण्यबाच्य तथा गुहपाड़ प्रवेश प्रकृष्टिच्च हरिश्वो जितमो जितेन्द्रिय गाँधारच्चवासच्चातपस्तोतिर्नर तो महागीतों महानृत्यो हपरोगन से महाकेतुम महा मैं कसाल चरस आवेदनीय आभेशा सर्वगंद सुखावह तोरनस्तार नवाता परिधि पतिके चरा है सम्योगवधन वृद्धो हतिबृद्धो गुणाधिका है नित्य आत्मा सहजचा देवासुर पतिपति हे युक्तिच्युक्त भावचा देवोदिविस्वार्थन आषाढच्च सुषाढच्च ध्रुवोदहरणो हरिः हरः मानेभ्यो वसुश्रेष्ठो महापदः शिरोहारिविमर्शच्च सर्वलक्षणलक्षितः अक्ष अक्षच्चरथयोगी च सर्वयोगी महाबलः समाम्नायो समाम्नाय स्थिरदेवो महारदः निर्जीवो जीवनो सुभाक्षो बहु कष्कशः न रत्नप्रभूतरत्नाङ्गो महार्णवत् निपानवेत् मूलं विशालोऽभृतो व्यक्तो व्यक्तस्तपो निधिः आरोहणो दिरोहच्चाशीलधारी महायशः सेनाकल्पमहाकल्पो योगो योग हरिः युगरूपो महारूपो पंडितो न्यायनिर्वाणप्रपादपण्डितो ह्यचलोपमः महा। बहुमालो महानाङ्गो मणिविद्धो जटादरः स्वर्गस्तुमुखः शरः सर्वायुदः सः निवेदसुखजाता सुगान्धारो महाधनुः गन्धपाले च भगवानुत्थानः सर्वकर्मणां मान्धानो बहुलो वायुः सकलः सर्वलोचनः तलस्तालकरस्ताले मूर्धसंहाननो महान् क्षत्री शतजिह्पःसहस्रपात् सहस्रमूर्धा देवेन्द्रा सर्वदेवमयो गुरुः सहस्रबाहुस्सर्वाङ्गः शरण्यः सर्वलोककृत पवित्रं त्रिकुन्मन्त्रकनिष्ठकृष्णः ब्रह्मदण्डविनिर्माता शतिघ्नीशक्तिमान् पद्मगर्भो महागर्भो ब्रह्मगर्भो जलोद्भवः ब्रह्म ब्रह्मविद्ब्रह्मणो गतिः अनन्तरूपो द्विग्मतेजा स्वयं भुवः ऊर्वत्मा पशुपति वातरंहा मनोजवः चन्दनी पद्मनानग्रा सुरभ्योत्तरणो नरः कर्णिकारामःलमौलिः विनाक्रुत् उमापतिरुमाकान्तो जाह्नवी वरो वराहो वरदो वरेण्यः सुवः स्वनः महाप्रसादो दमनशत्रुः श्वेतपिङ्गळः प्रीतात्मा परमात्मा च प्रयतात्मा प्रधानदृत सर्वपार्श्वमुखस्रक्षो धर्मसादरणोवरः चराचरात्म सूक्ष्मात्मा अमृतो गोपृषेश्वरः सादृश्यसुरादित्यो विभस्वान् सवितामृतः व्यासस्वर्ग सुसङ्क्षेपो विस्तरः नरः ऋतुसंवत्सरो मासः पक्षसंख्या समापनः कलाकाष्ठा न मात्रा मुहूर्ताक्षपाक्षणा युक्ष्मक्षेत्रं प्रजाबीज्यं सदसद्वक्तमव्यक्तं पिता मातापितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टम् निर्वाणं ह्रादनं चैव ब्रह्मलोकपरागतिः देवासुरविनिर्माता देवासुरपरायणः देवासुरगुरुर्देवो देवासुरनमस्कृतः देवासुरमहामात्रो देवासुरगणाश्रयः देवासुरगणाध्यक्षो देवासुरगणाग्रणी देवादिदेवदेवश्चा देवासुरवरप्रदः देवासुर देवासुरेश्वरो विश्वो देवासुरमहेश्वरः